शिवकवचं श्रीपार्वत वत्स देव देवेस जगतं हितकारक श्रीशिव उवाच शिवस्य कवचं पुण्यं कथयस्य मयि प्रह गुज्झद्गजत्तरं देवी कवचं सर्वकामदं न देयं भक्तिहिनाय निन्दकाय विशेषतः दुर्गाय न च दुष्टाय दातव्यं शिवः भवेत् न वक्तव्यं मम प्रीतिकरं प्रिये इदं कवचं यत्या शिवलिङ्गकम् पूजिते कल्पकोटिस्तु तस्य सिद्धिर्न जायते ज्ञातु कवचं देवी सकृदा पूजयेच्छिवं धर्मात्मकामक्षं च नत्र संशय शिरो मे ईश्वरः पातु कण्ठं पतु महेश्वरः हृदयं पातु नन्दीश नाभिं पातु पिनकध्रिक् पार्सौ मे शङ्कराः पातु पृष्ठं पतु वृषधजः स्कन्धौ पातु महादेव भुजौ पातु सदाशिवः नेत्रै गङ्गाधरः पातु पातु घ्रानमुमापतिः गिरीशवदनं पातु चिबुकं त्रिपुरन्तकः कृत्तिवासो भ्रुवौ भालं पञ्चाननहोऽवतु बाहुदन्दं हरः पातु परदन्दं कपालभृत् बमों देव नखग्रं च सदाशिवः लिङ्गं पातु मम केशः कोटिं कामङ्गनासनः शम्भुः पातु पददन्दमीशः पातु पदङ्गुलिः रोमोकूपं सदा पातु विश्वेश्व विश्वरूपधृक् उद्धादिक्षु पातु मङ्गपर्वतीपतिः श्रीकण्ठः पातु सर्वत्र नीलकण्ठः सदा गृहं वज्रं मृत्युञ्जयः पातु पुत्रन् मे चन्द्रशेखरः विश्वरूपधनं पातु धन्यं पातु सितं सुवृत् शितीकण्ठः पोषुन् पातु विद्ं पतु त्रिलचनः सुलोपानिस्तु समरे पातु मां शत्रुसङ्कटेः रजद्वारे शशाने च धर्मकर्जे विशेषतः निशायाञ्च दिवाभागे सन्धायोरुभोयोरपि भयैश्च ज्ञानकाले च धर्मकर्ये विशेषतः सर्वत्र पातु देव विश्वनाथस्तु सर्वदा मृत्युकाले सरजस्तु शिवो नाम प्रजतनतः स एव मखमप्नोति जायते शिवसन्निद्धौ ইতি দ্রয়ামলে পার্বতী শিব সংবাদে শিবস কবচং সমাপ্ত ভিডিওটি ভালো লাগলে লাইক করুন শেয়ার করুন আর চ্যানেলটি সাবস্ক্রাইব করে আমাদের পাশে থাকুন